सांख्यमते अहंकारः कतिविधः त्रिविधः तत्त्वमसि कीदृशी लक्षणा जहत् अजहत् लक्षणा। सांख्यमते सूक्ष्मशरीरे कति अवयवाः सन्ति अष्टादश अवयवाः सन्ति। मघवन् कस्य देवतायाः उपाधिर्वर्तते इन्द्र। किरात अर्जुनस्य प्रतिसर्गस्य अन्तिमं पदं भवति लक्ष्मी। कः जीवन्मुक्तिं न स्वीकरोति मीमांसकः। ज्ञानस्य प्रत्यक्षत्वं को न स्वीकरोति नैयायिकः। न्यायमते पदार्थत्वं किम् अस्ति अखण्ड उपाधिः। द्वा सुपन्ना सयुजा सखाया। ये किस उपनिषद की सुक्ति मुंडको उपनिषद। मातृदेवो भव पितृदेवो भव ये तैत्तिरीय उपनिषद की सुक्ति। अहल्या शाप विमोचनम कस्मिन् काण्डे वर्णितमस्ति बालकाण्डे। अग्नोपनः कः भवति अग्नि।